द्वितीयः सम्बन्धः अस्ति स्वघटकत्वाभिमतेतरावृत्तिविधेयवत्वम्। स्वघटक निर्धार्यमाणत्वाभिमतेतर द्वितीयः स्वघटक निर्धार्यमाणत्वाभिमतेतर निर्धार्यमाणत्वाभिमतेतरावृत्तिविधेयवत्वम्। स्वघटक निर्धार्यमाणत्वाभिमतः यावत् अवृत्तिविधेयवत्वः। तत्र प्रथमः सम्बन्धः स्वघटकत्वम्। स्वघटकत्वम् स्वं द्विसमुदायः तद्घटकः द्विजः तद्घटकत्वं द्विजः इति प्रथमसम्बन्धः। द्वितीयः सम्बन्धः अस्ति स्वघटकत्वाभिमतेतरावृत्तिविधेयवत्वम्। तत्र स्वं द्विसमुदायः तद्घटकत्वाभिमत द्विज तद् इतरक्षत्रियाणि तत्र आवृत्तिधर्मश्रेष्ठत्वं तद्वत्वं श्रेष्ठः तदवृद्धर्मश्रेष्ठत्वं द्विजे इति सम्बन्धत्वेन निर्धारणावधेः निर्धार्यमाणे अन्वयः भवति। एवञ्च प्रकृते निरजुत्याद्वरे इत्यस्मिन् सूत्रे निर्धारणावधिः अस्ति अदारतसमुदायः निर्धार्यमाणम् अस्ति अन्त्यत् निर्धारणप्रयोजकी भूतधर्मः अस्ति अन्त्यत्वम्। तत्रापि निर्धारणावधिः अदारतसमुदायस्य निर्धार्यमाणे अन्ते अचि स्वघटकत्वाभिमतेतरावृत्तिविधेयवत्व एतत् उभयसम्बन्धेन अन्वयः भवति। तथा तत्र स्वम् अदारतसमुदायः तद्घटकः अन्त्यात् तद्वत्वम् अन्ते अचि इति प्रथमसम्बन्धः। द्वितीयः सम्बन्धः अस्ति स्वघटकत्वाभिमतेतरावृत्तिविधेयवत्वम्। तथा स्वम् अदारतसमुदायः तद्घटकत्वाभिमत अन्त्यात् तदितर प्रथमाद्यत् तद्वत्वं तद् अवृत्तिविधेयः अन्त्यत्वम् अन्ते इति कृत्वा निर्धारणावधेः निर्धार्यमाणे अन्वयः भवति। एवं अपरः प्रकल्पः अस्ति निर्धारणावधेः निर्धार्यमाणे नान्वयः अपि तु निर्धारणप्रयोजकी भूतधर्मे अन्वयः भवति। अत्र कथं पुनः एकवारं निर्धार्यमाणः निर्धारणम्